श्रीगुरुभ्यो नमः। हरिः ओम्। श्लोकाध्ययनम् इत्याख्यायां मालिकायाम् अद्यतनश्लोकः अत्र विद्यते। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। एतस्य श्लोकस्य पदच्छेदः एवं भवेत्: कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमः नमः। एतस्य श्लोकस्य अन्वयं पश्यामः। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमः नमः। एतस्य सामान्यः संस्कृतभावार्थः एवमस्ति। जानन्तु, अत्र श्रीकृष्णस्य प्रार्थना अस्ति। महाविष्णुं भिन्नभिन्ननामभिः वयं स्तोत्रं कृत्वा नमामः। अत्र गोविन्दाय नमः नमः इति प्रणामं कुर्मः। यः गाः रक्षितवान् सः गोविन्दः, पुनश्च यः गां भूमिं रक्षितवान् सः गोविन्दः अस्ति। तादृशाय नमो नमः। कीदृशः सः? सः कृष्णः वर्तते, सर्वान् आकर्षति कृष्णः, तस्मै नमो नमः कृष्णाय। पुनः कीदृशाय? वासुदेवाय, वसुदेवस्य सुताय पुत्राय। पुनश्च कीदृशाय? हरये, यः हरिः वर्तते तस्मै हरये, सर्वान् रक्षति तादृशः हरिः रक्षकाय हरये नमो नमः। ततश्च परमात्मने, यश्च महान् आत्मा भवति सः परमात्मा भवति, तस्मै परमात्मने भगवते नमो नमः। ततश्च प्रणतक्लेशनाशाय, यः भगवन्तं महाविष्णुं हरिं शरणं गच्छति तस्मै अभयं यच्छति एषः। पुनश्च यः नतः भवति, भक्त्या यः प्रार्थयति, यः शरणं गच्छति, तस्य क्लेशानां नाशं करोति, तादृशः भवति भगवान् विष्णुः परमात्मा, तस्मै गोविन्दाय नमो नमः इति अत्र प्रार्थना विद्यते। अयं श्लोकः अनुष्टुप् छन्दसि वर्तते। एकवारं श्लोकं गायामः। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। अन्यमेकं श्लोकं स्वीकृत्य पुनः आगमिष्यामि। तावत्पर्यन्तं शुभमस्तु। धन्यवादः।